मोक्षाणं विघ्नध्वान्तनिवारणैकतरणस्य मत्तगरुडो विघ्ने भवञ्चाननः विघ्नोत्तम विघ्नेश्वरः पान्तवपुषं पूर्णेन्दुबिम्बाननं भद्राकारमुमापतिं पशुपते हृत्सङ्गमध्यस्थितं पाशं मोदकमङ्कुशं सरसिजं वासं दधानं परं वन्दे गणनायकं भवहरं चन्द्रानवरोऽयं शिवं गजाननं भूतगणाधिसेवितं कपित्तजम्बूफलसारुभक्षितम् उमासुतं शोकविदश्चूढवः श्रीमन्महागणाधिपतये नमो नमः। उपचारिकस्नान समर्पयामि अथ पञ्चामृतम् शर्करापदसंयुत पञ्चामृतेन स्नपनं क्रियता गणनायकायामे क्षीरस्नानानन्तरं ध्यानामेश्वर सर्वभूतानां ब्रह्मादिपदर ब्रह्मणो दर्श विष्णोरस्वस्य वादिनः अभिनो मुखाकरत्प्रणायोगुं शितारिषत् स्नापयामि धति स्नानानन्तरं ज्योतिरसि तेजोसि देवो वस्सवितोत्पुनः वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्नापयामि मधुवातारुताजते मधुश्चरन्ति सिन्धवः माध्वेर्न सन्वोषदे रक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधुभ्योरस्तु नः पेरिन्द्राय सुभवेतु नाम्ने स्वादरमित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अधाभ्यः नीर्या अपला पुष्पायाश्च पुष्पिणे बृहस्पतिस्तनोदाकानो मञ्चत्वगुं हसः पोवा इदमासंसलिलमेव स प्रजा पतिरेकः पुष्करपर्णे शुद्धोदकेन स्नापयामि प्रकाव्यभूषणे ब्रवाण देवो देवानाञ्जलिमाविभक्ते श्रुतिबन्धुः पावकत्पदावराहोऽभ्येतिरे भण्डभूतानां स्वामि भूपक्वये श्रियं दिव्यपरिमलगन्धोदक समर्पयामि कुङ्कुमङ्गाञ्जलं दिव्यङ्गामण्याङ्गामसम्भवशम्भो अतिशान्तिं प्रयच्छ हरिद्रावेदसंयन्ता सर्वाभरणभूषिता सर्वालङ्कारमुक्त्या हि देवत्वा प्रतिगृह्यताम् त्रां समर्पयामि महतशुद्धोदका ॐ विशुषीदगणपते गणेशत्वामाहुर्विप्रथमं कवीनारुते त्वत्क्रियते केचन विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् क्षीरेण दन्ताय विद्महे वक्रतुण्डाय धीमहि सम्राजपतिं जनानामासन्नापात्र जनयन्तमेवाः श्रीमहागणार्पयामि द्राक्षागर्जोरसंयुक्तन्नारिकेलफलान्वितं मधुशर्करसमायुक्तं निवेदयामि प्राणापाणव्याण उदारसपाणब्रह्मणे नमः। नैवेद्यं निवेदयामि मध्ये मध्ये पानीयं समर्पयामि अनन्तरं शुद्धाचमनीयं समर्पयामि। भगवन् गिरिजाननुजाता जय जय गणनाथ भगवन् गिरिजातनुजाता गणनाथ शिवसुतनन जन परिपालक देवा स्वामिन् जय जय गणनाथ वक्रासुण्डाते पूज्या शीघ्रादैर्भक्त्या वक्रासुण्डाते पूज्या शीघ्रादैर्भक्त्या
समर्पयामि मुखाम्बुजे आचमनीयं समर्पयामि उपचारिकम् ॐ अस्य श्रीरुद्रस्य कृष्णस्य अनुष्ठुप्छन्दः अघोर ऋषिः ऋषणमूर्तिस्वरूपो योऽसास्तु भस्तिस्रः वन्दय सप्तानुष्टुभोद्वे जगत्यो परमेष्ठी ऋषिः सुगन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वतत्त्वात्मने करतलकरपृष्ठाभ्यात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखाये वषट् सुगन्धात्मने कवचायहम् ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् सर्वतत्त्वात्मने करत्राय చాలా మంది నిద్రపోతున్నట్టు కనబడుతున్నారు. ఇలాంటివి మన హిందూ ధర్మాన్ని కాపాడుకోవాలంటే ఇలాంటి కార్తీక మాసం పరమేశ్వరుడికి శివం బభూవతే ధనుః శివాశరవ్యాయ కవతయానో రుద్రమృడయాయ యాతే రుద్ర శివా ధనోరఘోరా పురుషం జగత कालाय कालाग्नि रुद्राय
नमो नमो अस्मेभ्यो स्वपदिभ्यस्तवो नमः सहस्रयोजने बधन्वानि तक्षमातराः रुद्रा उपस्थिताः वृक्षेषु सस्मिञ्जराणि लग्रीवा विलोहिक्षे ये दिव्येषामन्नो वादो वर्षमितवस्तेभ्यो प्राथेर्दश दक्षिणा दक्षिणान् बबोधं वेदरामे शम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वेधनात् अपमुद्युर् नश्यतु आयुर् వర్ధతాం. మళ్ళీ ఓం నమ శివాయ అనుకుంటుండాలి. నా రుద్రో రుద్రమ చేయదు. శివుడికి అభిషేకం చేయాలంటే రుద్రుడికి అభిషేకం చేస్తేనే పరమేశ్వరుడు స్వీకరిస్తాడనమాట. दक्षश्च मे फलञ्च महोजश्च मे सहश्च महायुश्च मे जनादमात्मा च मे तनूश्च मे शर्वच मे वरवच मे गानि च मे परोपौच च मे शरीराणि च मे समाधिपत्यं च मे मन्यं च मे भामश्च मे मश्च मे मश्च मे जेमा च मे महिमा च मे महिमा च मे प्रतिमा च मे भस्मा च मे दाघुया
महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे पूषा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे पौष्यश्च मे वाग्देवश्च मे आर्यो जडश्च मे विद्भश्च मे परेश्च मे वेदिश्च मे दिष्टयाश्च मे सुदश्च मे चमसाश्च मे ग्रावाणश्च मे सर्वश्च मौपरमाश्च मे धरश्च मे पूर्णाशाश्च मे पददाश्च मे वृदश्च मे स्वगाकारश्च मे धर्मश्च मे तश्च मे सूर्यश्च मे दित्यवाश्च मे दित्योऽभि च मे पञ्चाविश्च मे पञ्चाविश्च मे त्रिवत्सश्च मे त्रिवत्सश्च मे मायेकायगुंशतिश्च मे त्रयोनिगुंशतिश्च मे पञ्चविगुंशतिश्च मे सप्तविगुंशतिश्च मे नवविगुंशतिश्च मायेकत्रिगुंशतिश्च मे त्रयस्त्रिगुंशतिश्च मे त्रयस्त्रश्च मे स्तौच मे द्वादश मे द्विगुंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे क्षत्रियाश्च प्रसवश्च जगतश्च सुवश्च मूर्ताश्च विस्मयश्च न्यायनश्चान्त्यश्च भुवनश्च भुवनश्च विपतिश्च विश्वे देवासोक्तवाच पृथिवीमा कर्मा उदाम्रगत्वस्येषाणः तिरोहते तावाणस्य महिमा ज्यायागुश्चपूरुषः कृपादूर्ध्व उदयेत् पुरुषं व्यक्रामत शासनानशने अभि नमः शिवाय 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 प्रतिमन्त्रशब्दं यज्ञोपवीतं बलमस्तु दिग्वये श्रियं परिमलगन्धान् धारयामि सुमङ्गलीर्यं मधुरिमां समेतपश्चतशोभासीं मूर्णानि समर्पयामि डबलाक्षतानि समर्पयामि ॐ सवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः शर्वलिङ्गाय नमः शिवाय नमः शम्भवे नमः देवाय नमः वाक्षाय नमः पद्भिने नमः नीललोहिताय नमः सिंहपराय नमः उग्राय नमः कपालिने नमः कामालये नमः भगासुरसूधनाय नमः गंगाधराय नमः कृपानिधये नमः भीमाय नमः धराय नमः कैलासवासिने नमः कवचिने नमः कठाराय नमः पुरान्तकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतपतये नमः ॐ स्थानवे नमः महिर्बुद्ध्याय नमः दिगम्बराय नमः मूर्तये वर्गप्रदाय नमः अनन्ताय नमः तारकाय नमः विश्वेश्वरः स्वामिने नमो नमः नानाविध परिमल श्री विशालाक्षी समेत काशी विश्वेश्वर स्वामिने पदाभ्यो नमः